पीतं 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 केशे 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 रिपोः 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 अपि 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 असृजि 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 रथपदे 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 संसृते संश्रिते संश्रिते अपि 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 उत्कट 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 अक्षम् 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 चन्द्राधः चन्द्रादः चन्द्रादः कारिः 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 यन्त्रे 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 वपुषि च वपुषि च वपुषि च दलने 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 मण्डले च मण्डले च मण्डले च स्वर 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 अङ्कम् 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 हस्ते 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 वक्त्रे च वक्त्रे च वक्त्रे च हेतिस्तबकितम् हेतिस्तबकितं हेतिस्तबकितम् असमम् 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 लोचने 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 मोचने च मोचने च मोचने च स्तात् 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 अस्तोकाय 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 धाम्ने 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 सुरवरपरिषत् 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 सेवितं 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 दैवतं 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 वः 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 पीतं केशे पीतं केशे पीतं केशे रिपोरपि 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 असृजि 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 रिपोरप्यसृजि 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 रथपदे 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 संसृतेऽपि संश्रितेऽपि संश्रितेऽपि उत्कट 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 संसृतेऽप्युत्कट संश्रितेऽप्युत्कट संश्रितेऽप्युत्कट अक्षम् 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 संसृतेऽप्युत्कटाक्षम् संश्रितेऽप्युत्कटाक्षम् संश्रितेऽप्युत्कटाक्षम् चन्द्राधः कारिः चन्द्राधःकारिः चन्द्राधःकारिः यन्त्रे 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 वपुषि च दलने वपुषि च दलने वपुषि च दलने मण्डले च मण्डले च मण्डले च स्वराङ्कम् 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 हस्ते वक्त्रे च हस्ते वक्त्रे च हस्ते वक्त्रे च हेति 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 स्तबकितमसमम् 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 लोचने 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 मोचने च मोचने च मोचने च स्तादस्तोकाय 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 धाम्ने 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 सुरवरपरिषत् सुरवरपरिषत्
सुरवरपरिषत् सेवितं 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 सुरवरपरिषत्सेवितं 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 दैवतं वः दैवतं वः दैवतं वः पीतं केशेरिपोरप्यसृजि रथपदे संसृतेऽप्युत्कटाक्षम् पीतं केशेरिपोरप्यसृजि रथपदे संश्रिते प्युत्कटाक्षं पीतं केशेरिपोरप्यसृजि रथपदे संश्रिते प्युत्कटाक्षम् चन्द्राधः कार्यन्त्रे वपुषि च दलने मण्डले च स्वराङ्कम् चन्द्राधःखारियन्त्रे वपुषि च दलने मण्डले च स्वराङ्कं चन्द्राधःखारियन्त्रे वपुषि च दलने मण्डले च स्वराङ्कम् हस्ते वक्त्रे च हेति स्तबकितमसमं लोचने मोचने च हस्ते वक्त्रे च हेति स्तवकितमसमं लोचने मोचने च हस्ते वक्त्रे च हेति स्तवकितमसमं लोचने मोचने च स्तादस्थोकाय धाम्ने सुरवरपरिषत्सेवितं दैवतं वः तोदस्तकाय धाम्ने सुरवरपरिषत्सेवितं दैवतं वः स्तादस्तोकाय धाम्ने सुरवरपरिषत्सेवितं दैवतं वः पीतं केशेरिपोरप्यसृजि रथपदे संसृतेऽप्युत्कटाक्षं चन्द्राधः कार्यन्त्रे वपुषि च दलने मण्डले च स्वराङ्कम् हस्ते वक्त्रे च हेति स्तबकितमसमं लोचने मोचने च स्तादस्थोकाय धाम्ने सुरवरपरिषत्सेवितं दैवतं वः।